ओम श्री हरि परमात्मने नमः। हरि ओम। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्त भूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। स्तोत्रम्। जय श्री हरि ओम। विश्वं विष्णु वषट्कारो भूत भव्य भवत्प्रभो भूतकृत भूत भृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागते अव्यय पुरुष साक्षी क्षेत्रज्ञोक्षर एव च योगो योग विधाम नेता प्रधान पुरुषेश्वर नारसिंह वपो श्रीमान केशव पुरुषोत्तमः सर्व शर्व शिव स्थाणुर्भूतादिर्निरव्यय संभवो भावनो भरता प्रभव प्रभुरीश्वर स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनोधाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभु विश्वकर्मा मनुस्तष्टा स्तविष्ट स्तविरोध्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिक् कुब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठ श्रेष्ठ प्रजापते हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिदः सर्वादिरच्युतः वृषा कपिर्मेयात्मा सर्वयोगी विनश्रतः वसरो वशुमनाः सत्य समात्मा सम्मितः समः अमोघः पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा वब्रुरु विश्वयोनि शुचिस्रवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुक विश्वक्षेनो जनार्दनः वेदो वेद विदव्यंगो वेदांगो वेद वित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दष्टः चतुर्भुजः भ्राजशृणुं भोजनं भोक्ता सहस्रणुर्जगदादिजः अनगो विजयोजेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मानियमो यमः वैद्यो वैद्य सदा योगी वीरः माधवो मदो अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश्य वपो श्रीमान मे आत्मा महाधृतिक महेश्वासो महीभर्ता श्रीनिवास शतां गते अनिरुद्धः सुरानंदो गोविंदो गोविदाम्पति मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुत्पा पद्मनाभः प्रजापतेः अमृत्युः सर्वदृक्सिंहः संधाता संधिमान स्थिरः अजो दुर्मसरणः शास्त्रा विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धामः सत्यः सत्य पराक्रमः निमिषो निमिषहस्रग्वी वाचस्पतिरुदारधिः अग्रणिः ग्रामणिः श्रीमान न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्त्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अह संवर्तको बहनरनिरोधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदिग्विश्वभुग्विभो सत्कर्ता सत्कृतः साधुर्जन्यरुनारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचे सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धसाधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसु नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मंत्रश्चंद्रशुर्भास्करः द्युति अमृतांशुद्भवो बाणो शशबिंदु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृत युगावर्तो नैकमायो महासनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तचित्
इष्टो विशिष्टः शिष्टेशः शिखंडी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानां प्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरंदरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भः शरीरभृत महर्षिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः सरभूभीमः समयज्ञो हविरहरे सर्वलक्षण लक्षण्यो लक्ष्मीवांसमितञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः पररिद्धि परमस्पष्टः स्तुष्टः पुष्टः सुभीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुंठः पुरुषः प्राणः प्राणदः प्रणवः तथो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतो सुदर्शनः कालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्वेणः स्तविष्ठोर्भूर्धर्मयूपो महामकः नक्षत्र नेमिर्नक्षत्री क्षमः क्षामः शमीहनः यज्ञो महेजस्य क्रतुः सत्रं शतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः स्वैरतः मनोहरो जित्क्रोधो वीरवाहुर्विदारणः पापनः स्ववशो व्यापी नैकात्मानेक कर्मकृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्म कृतधर्मी सदसक्षरं शरम अविज्ञाता सहस्त्रांशु विधाता कृत लक्षणः गभस्तनेमिः सत्त्वस्थः सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देव बृहद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूत बृहद्भोक्ता कपीन्द्रो भूरदक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दार्शाः शाश्वतां पतिः जीवो विनयता साक्षी मुकुन्दोमिति विक्रमः अम्बो निधरनन्तात्मा महोदधिशैवोऽन्तकः अजो महार्ह स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः ऋतुदस्त्रिदशाध्यक्षो महाशृंगः कृतान्तकृतः महावराहो गोविन्दः सुषेणः कनगांगति गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदः स्वांगोजितः कृष्णो दृढः शङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहस्रणोर्गतिशतमः सुधन्वाखंड परशुर्धारणो द्रवणप्रद दिविस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः शामा साम गह साम निर्वाणं भेषजं भिषक तन्यासकृच्छमः शांतो निष्ठा शांति परायणम् तुमांगः शांतिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेम कृच्छविः श्रीवत्सवक्षा श्रीवासः श्रीपति श्रीमतांवरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान लोकत्रयाश्रयः स्वच्छ स्वंग सतानंदो नंद्र ज्योतिर्गढ़ेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चुर्निश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिस्मान अर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रद्युम्नोमिति विक्रमः कालनेमि निहावीरः शौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कांता कृतागमः अनिर्देश वपुर्विसृणो वीरोन्नतो धनंजय ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवेः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतः स्तोतारणप्रियः
पूर्ण पूर्यता पुण्य पुण्य कीर्तिर्नामय मनोजवस्तीर्थकरो वसुरेता वसुप्रदो वासुदेवो वसुर्वसुमनाः हविः सद्गति सत्कृति सत्ता सद्भूति सत्यपरायणः शूरसेनो यदुश्रेष्ठ सन्निवास स्वयामुनः भूतावासो वासुदेव सर्वासुनलः दर्पः दर्पदोद्रप्तो दुर्धरुथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः एकोनेकः सवः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगतिः वीरः विषमः शून्यो गताशीरश्चलश्चलः अमानी मानदोमान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजोधन्य सत्यमेधा धराधरः तेजो वृषो धृतिधरः सर्वशस्त्रवृतांबरः रुद्रो निग्रहो व्यग्रो नेकशृंगो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतेः चतुरात्मा चतुर्भावश्चतुर्वेद विधेयकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहात् तुमांगो लोकशारंगः स्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनःशृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुर्रक्षोभ्यः सर्ववागी सुरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंद पर्जन्यः पावनो नीलः अमृतांशो मृतवपु सर्वज्ञः सर्वतोमुखः सुलभः सुब्रतः सिद्धः शत्रुच्छत्रुतापनः निग्रोधो दुम्बरोषस्तश्चाणूरांध्रनिषूदनः सहस्राची सप्तजीवा सप्तैधा सप्तवाहनः अमूतरनगयो चिन्तयो भयकृत भयनाशनः अणुर्विरहत् कुशस्थूलो गुरुर्भिन्निर्गुणो महान् अधृतः स्वधृतः श्वास्य प्राङ्गवंशो वंशवर्धनः भारभृत कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमयतादमः अपराजितः सर्वसहो नियंता नियमो यमः सत्ववान सात्विकः सत्य सत्य धर्म परायणः अभिप्रायः प्यारहोरः प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत भुग्बिभो रविर्विरोचनः सूर्य सविता रविलोचनः अनंतो हुत भुग्भोक्ता सुखदो नेकजोग्रजः अनिर्वीणः सदामर्षि लोकाधिष्ठानम् अद्भुतः सनातन सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रः कुंडली चक्री विक्रम म्यूर्जित शासनः शब्दातिगः शब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिण क्षमिणांबरः विद्युतमो वीतभयः पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः परिवस्थितः अनन्तरूपो अनन्तश्री जितर्मन्युर्भयापः चतुरेस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरांगदः जननो जनजन्मादिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः उदगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधेकात्मा जन्म मृत्यु जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञव्रत यज्ञकृत यज्ञ यज्ञ भोग्य यज्ञ साधनः यज्ञान्तकृत यज्ञगुह्यं मन्नं मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनः सृष्टा चिदीशः पापनाशनः शंख प्रनंद की चक्री श्रांग धनवा गदाधरः रथांग पाणिं रक्षोभ्य सर्वप्रहरणायुध ओम नमः जनमाली गतिशांगी चक्री चनंदकी विमान नारायण वासुदेवो विरक्षतु जनमाली गदिश्रांगी शंखी चक्री चनंदकी विमान नारायणो विष्णु वासुदेवो विरक्षतु। ओम श्री हरि परमात्मने नमः। ओम श्री विष्णु भगवान।